ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्य प्रचोदयात्। जब जीवन में अंधेरा बढ़ने लगे, जब मेहनत के बाद भी परिणाम ना दिखे और आत्मविश्वास डगमगाने लगे, तब केवल प्रार्थना नहीं, प्रकाश चाहिए। यह मंत्र उसी प्रकाश को जगाता है। ओम भास्कराय विद्महे। यह मंत्र सूर्य से शक्ति नहीं मांगता, यह हमारे भीतर छिपे सूर्य को जगा देता है। तेज आत्मबल और आत्मविश्वास में वृद्धि, भ्रम, डर और मानसिक थकावट से मुक्ति, शरीर में ऊर्जा, ओज और सक्रियता, रुके हुए कार्यों में गति, सम्मान, नेतृत्व और निर्णय शक्ति, जीवन में स्पष्टता और दिशा। यह मंत्र विशेष रूप से उन लोगों के लिए है जो मेहनती है लेकिन भाग्य का साथ नहीं मिल पा रहा। सूर्योदय के समय सर्वोत्तम पूर्व दिशा की ओर मुख 21 या 108 बार जप के साथ भाव रखें। मेरे जीवन में अब अंधकार नहीं, प्रकाश है। मैं कमजोर नहीं हूँ, मेरे भीतर सूर्य का तेज है। ओम भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्य प्रचोदयात्। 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 ओम भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ
भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि
तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे
महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। सूर्य हर दिन उगता है बिना किसी से अनुमति लिए। आपके भीतर भी वही शक्ति है। इस मंत्र को रोज जपिए
और अपने जीवन को अंधकार से प्रकाश की ओर ले जाइए। ओम भास्कराय विद्महे, प्रकाश आपका स्वभाव है।